नमो नमो भवद्भ्यः सर्वेभ्यः श्रीमद्भ्यः। विगते पाठे कौमुद्याः द्वादिप्रकरणस्य उपसर्गात् सुनोति इति सूत्रस्य अवशिष्टो भागः शदिरप्रत्ययः इति च सूत्रं व्याख्यातमासीत्। अद्य तदग्रे स्तन्भेः इति सूत्रं व्याख्यातुं प्रारभ्यते। एक पदमिदं सूत्रमस्ति स्तन्भेः। स्तन्भि इति शब्दात् षष्ठी एकवचनम् अस्ति। स्तन्भेः अर्थात् स्तन्भ इत्यस्य धातोः किं भवति? यथा पूर्वम् अनुवृत्त्या अर्थः कृतः तथैव अस्यापि अर्थः कर्तव्यः। उपसर्गात् सुनोति इति सूत्रात् उपसर्गात् इत्यनुवर्तते। सहेः साडः सः इति सूत्रात् षष्ठ्यन्तं सः इति पदम् अनुवर्तते। अपदान्तस्य मूर्धन्यः इति सूत्रात् मूर्धन्यः इति अनुवर्तते। तर्हि अर्थो भवति उपसर्गस्थात् निमित्तात् परस्य स्तन्भधातोः सकारस्य मूर्धन्यः षकारादेशो भवति। येषु उपसर्गेषु षत्वनिमित्तम् इण् वर्तते तेभ्यः उपसर्गेभ्यः परस्य भवति। यत्र इण् नास्ति तस्मात् उपसर्गात् परत्वे सत्यपि न भवति। अतएव निषादः विषादः इत्यत्र सदेह सकारस्य षत्वं जातं, किन्तु प्रसादः अवसादः उत्सादः आसादः येषु न भवति। कुतः? उपसर्गेषु इणः अभावात्। तर्हि सूत्रस्य अर्थस्तु अवगतः। उपसर्गस्थात् निमित्तात् इण् रूपात् परस्य स्तन्भेः सकारस्य षत्वं भवति, मूर्धन्यादेशो भवति। अत्र सूत्रे स्तन्भ इति धातोः नकारोपधस्य पाठो वर्तते। तत् सहेतुकं वर्तते। नकारोपध पाठस्य प्रयोजनम् इदम् अस्ति यत् यो धातुः सौत्रः नकारोपधः भगवता सूत्रकृता पाणिनिना नकारोपधरूपेण कंठतः उक्तः स एव धातुः अत्र ग्राह्यः। न तु धातु पाठे यः पठितः इदित् ष्टभि स्कभि प्रतिबंधे ष्टभि इति शोपदेशः वर्तते। मूर्धन्य षकारस्य स्थाने धात्वादेः सहसः इति दन्त्यः सकारो भवति। षकार निवृत्तौ ष्टुत्व निवृत्तिर्भवति। तर्हि स्तभि इति रूपम् अस्ति। सः इदित् वर्तते। इकारस्य इत्संज्ञायां लोपे स्तभ इति अवशिष्यते। इदित्वात् नुमागमो भवति। नुमागमे कृते स्तन्भ इति रूपं जायते। तस्य अत्र ग्रहणं नास्ति। कुतः? तस्य स्तन्भ इति यद् रूपं तत् लाक्षणिकं। लक्षणेन नुम् विधायकेन सूत्रेण नुमि कृते तद् रूपम् आगतम्। स्तन्भ इति सूत्रकृता धातु पाठे धातु कार्यार्थं सूत्रे यत् पठितं रूपं तत् प्रतिपदोक्तम् आचार्येण कंठतः उक्तम्। स्तन्भ इति धातु पाठे धातुः पठितः नास्ति, अपितु अयं धातुः अस्ति इति अनुमीयते। कथम् अनुमीयते? धातोः विहितं यत् कार्यं स्नु स्ना विकरण रूपं तद् विधानार्थं सूत्रकारेण स्तन्भ इति
सूत्रे पठितम् अस्ति। अतः अनुमीयते यत् अयमपि धातुरस्ति। तत् सूत्रं किमस्ति? स्तन्भु स्तुन्भु स्कन्भु स्कुन्भु स्क्वीभ्यः श्नुश्च चात् श्ना अपि भवति। श्नुः श्नाः एतौ द्वौ विकरणौ भवतः। केभ्यः? स्तन्भु स्तुन्भु स्कन्भु स्कुन्भु इति सूत्र पठितेभ्यः अर्थात सौत्रेभ्यः, न तो धातु पाठे पठितेभ्यः। स्कुय इति धातु पाठे पठितः वर्तते। तेभ्यः पंचभ्यो धातुभ्यः श्नुः विकरणः अपि भवति, श्ना विकरणोऽपि भवति। तेन किम् अनुमितं? स्तुन्भु इत्यादयः चत्वारः धातवः सन्ति। धातु पाठे अपठिताः सन्तः अपि एते धातवः सन्ति। यतो हि धातुभ्यः एव लकाराः आगच्छन्ति। लकाराणां स्थाने तिङ् आदेशो भवति। तिङः सार्वधातुक संज्ञा भवति। कर्तर्थे सार्वधातुके परे शप विकरणो भवति। अन्येषु गणेषु शपं बाधित्वा श्यन् श्नुः श्ना शः इत्यादयः विकरणाः भवन्ति। धातुभ्यः एव भवन्ति एतानि कार्याणि। अतः अयमपि धातुरस्ति। कीदृशः धातुः? धातुपाठे पठितो न अपितु सौत्रः। स्तन्भेः इत्यत्र नकारोपधस्य पाठस्य प्रयोजनम् इदं यद् अत्र सौत्रः यः स्तन्भधातुः स एव गृह्येत प्रतिपदोक्तत्वात्, न तु ष्टभि इति इदित् यः धातुपाठे पठितः तस्य ग्रहणं। कुतः? तस्य लाक्षणिकत्वात्। परिभाषा वर्तते लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्। प्रतिपदोक्तः कः अस्ति? स्तन्भु स्तुन्भु इति सूत्रे पठितः स्तन्भधातुः आचार्येण कंठतः उक्तः। लाक्षणिकः कः अस्ति? धातुपाठे ष्टभि इति यः इदित् पठितः तस्य लाक्षणिकत्वं कथं? इदित्वात् नुमागमे सति तस्य स्तन्भ इति रूपं जायते। अतः तस्य अत्र ग्रहणं नास्ति। वादौ यह धातुः वर्तते ष्टभि प्रतिबंधे तस्य अत्र ग्रहणं नास्ति। अतः तस्य तु षत्वं न भवति। विस्तंभते अनुस्तंभते प्रतिस्तंभते अधिस्तंभते तत्र दन्त्यः सकारः एव तिष्ठति। अस्य भवति। कस्य? श्नु विकरणस्य श्ना विकरणस्य च सौत्रस्य धातुः। विष्टभ्नोति प्रतिष्टभ्नोति विष्टभ्नाति प्रतिष्टभ्नाति अनुष्टभ्नाति अधिष्टभ्नाति निष्टभ्नाति निष्टभ्नोति। येषु प्रयोगेषु सकारस्य षत्वे तकारस्य ष्टुत्वे उक्तानि रूपाणि सिद्ध्यन्ति। अवगतः? नकारोपद पाठस्य प्रयोजनं ज्ञातं। बहुवादिकस्य धातुपाठे पठितस्य ष्टभि प्रतिबंधे इत्यस्य ग्रहणम् अत्र न स्यात्, अपितु सौत्रस्य स्तन्भु स्तुन्भु इति सूत्रे पठितस्य स्तन्भेरेव ग्रहणं यथा स्यात्। तदर्थं स्तन्भे इति नकारोपधः स्तन्भधातुः पठितः। सम्यक् स्पष्टमस्ति? यत्र आचार्यः इच्छति उभयोः ग्रहणं स्यात्। स्तन्भ इति सौत्रस्यापि अष्टभि इति इदितः नुमिकृते स्तन्भ इत्यस्यापि तत्र आचार्यः स्तंभ इति ग्रहणं करोति। कुत्र कृतम् अस्ति स्तन्भ इत्यस्य उच्चारणम्? उदः स्था स्तंभोः पूर्वस्य उत्थानम् उत्तम्भनम् उदाहरणं वर्तते उद स्तम्भनम्। तत्र स्तंभ धातुः बहुवादिकः धातुपाठ पठितः अपि अस्ति। सौत्रः स्तन्भ इत्यपि अस्ति। यतो हि स्तंभ इति तु द्वयोरपि रूपं लाक्षणिकम् एव।
धातु पाठे यत् पठितं ष्टभि तस्य षकारस्य सत्वे ष्टुत्व निवृत्तौ इदित्वात् नुमागमे स्तंभ इति जायते नकारस्य अनुस्वारे परसवर्णे स्तंभ इति जायते यश्च यश्च शौत्रः स्तंभ इति तस्यापि नकारस्य अनुस्वारे परसवर्णे स्तंभ इति रूपं जायते तत्र द्वौ अपि धातु लाक्षणिकौ एव स्तः अतः तयोः एकस्य प्रतिपदोक्तत्वाभावात् लक्षणप्रतिपदोक्तयोः इति परिभाषा तत्र न प्रवर्तते अतः तत्र उभयोर्ग्रहणं भवति अत्रापि यदि स्तम्भेः इति सूत्रं स्यात् तदा उभयोर्ग्रहणं स्यात् स्तम्भेः इति अनुच्चार्य आचार्येण यत् नकारोपधः स्तंभ इत्यस्य उच्चारणं कृतं तेन इदं ज्ञातं यत् अत्र सौत्रस्यैव धातुर्ग्रहणम् अस्ति तस्य प्रतिपदोक्तत्वात् न तु धातुपाठपठितस्य ष्टभि प्रतिबन्धे इत्यस्य तस्य लाक्षणिकत्वात् स्पष्टं जातम् अत्र यह प्रश्नः अस्ति तस्य उत्तरम् आचार्येण मूले एव दत्तम् प्रश्नः कः अस्ति सदिरप्रतेः इति सूत्रं पृथक् स्तन्भेः इति सूत्रं पृथक् किमर्थं कृतम् द्वाभ्यामपि सूत्राभ्यां स्वदेः स्तन्भेश्च सकारस्य षत्वं विधीयते तर्हि द्वयोः स्थाने एकमेव सूत्रं कर्तव्यम् आसीत् तत् किं भविष्यति सदिस्तन्भ्योरप्रतेः इति एकं सूत्रं स्यात् पृथक् पृथक् सूत्रद्वयं किमर्थं कृतम् अयं प्रश्नः अस्ति भवितुम् अर्हति न प्रश्नः तस्य प्रश्नस्य उत्तरं लिखितम् अस्ति कौमुदीकृता योग विभाग उत्तरार्थः उत्तरं यत् सूत्रं स्तन्भेः इति सूत्रस्य उत्तरं सूत्रं वर्तते अवाच्चालम्बन विदुर्ययोः एतदर्थं योग विभागः कृतः वर्तते कथनस्य तात्पर्यं किम् अवाच्चालम्बना विदुर्ययोः इति उत्तरसूत्रे स्तन्भेः एव अनुवृत्तिः यथा स्यात् स्तन्भ धातोः एव सकारस्य आलम्बने आविदुर्ये च अर्थे षत्वं यथा स्यात् अवात् परस्यापि अवाच्च अवात् इत्युपसर्गात् परस्यापि स्तन्भेः सकारस्य षत्वं भवति कदा भवति यदा धातोः अर्थः आलम्बनं वा आविदूर्यं वा स्यात् तदा अस्मिन् सूत्रे स्तन्भेः इत्यस्यैव अनुवृत्त्यर्थं योग विभागः कृतः अर्थात् यदि एकं सूत्रं क्रियेत सदिस्तन्भ्योरप्रतेः इति तदा तु अग्रिमे सूत्रे अवाच्चालम्बना विदुर्ययोः इत्यत्र सदिस्तन्भ्योः इति सम्पूर्णस्य पदस्य अनुवृत्तिः स्यात् तदा यथा स्तन्भधातोः सकारस्य षत्वं स्यात् तथैव सदेः अपि सकारस्य षत्वं स्यात् तत्तु नेष्ठम् अवात् उपसर्गात् परस्य सदेः सकारस्य षत्वं नेष्ठम् केवलं स्तन्भेः एव सकारस्य षत्वम् इष्टमस्ति तत्सिद्ध्यर्थम् आचार्येण शदिरप्रतेः इति पृथक् सूत्रं कृतम् स्तन्भेः इति पृथक् सूत्रं कृतम् तेन किं भवति आगामिनि सूत्रे स्तन्भेः इत्यस्यैव अनुवृत्तिर्भवति अवात् परस्य स्तन्भेः सकारस्य षत्वं भवति सदेः परस्य तु अवात् परस्य सदेः इत्यस्य तु न भवति तत्रापि पुनः
प्रश्नः उपस्थापयितुं शक्यते यद् एकसूत्रे कृतेपि यत्र स्वरितत्व प्रतिज्ञानं तस्यैव अनुवृत्तिर्भवति क्वचित् एकदेशोऽप्यनुवर्तते इति परिभाषा अपि वर्तते। स्तन्भ इत्येतस्मिन् मात्रे स्वरितत्व प्रतिज्ञा बलात् तस्यैव अनुवृत्तिः भवितुम् अर्हति। सदि इत्यत्र स्वरितत्वस्य प्रतिज्ञानाभावात् तस्य अनुवृत्तिर्न भविष्यति। सदि स्तन्भ्योरप्रतेः इति एकस्मिन् सूत्रे अपि सूत्रिते तत्र स्तन्भ इत्येतावदंशे एव स्वरितत्व प्रतिज्ञानम् आचार्येण करिष्यते। अतः तन्मात्रस्यैव अनुवृत्तिः उत्तरसूत्रे भविष्यति। पुनः योगविभागः किमर्थः इति प्रश्नः तिष्ठति एव। अतः पुनस्तस्य प्रश्नस्य उत्तरं दत्तम्। किम् उत्तरम् उक्तम्? किञ्च अप्रतेरिति नानुवर्तते। यदि एकं सूत्रं स्यात् सदि स्तन्भ्योरप्रतेः इति तदा अप्रतेः इत्यस्य सम्बन्धः उत्तरसूत्रे स्यात्। उत्तरसूत्रेऽपि स्यात् स्तन्भेः इत्यत्रापि स्यात्। यदि पृथक् पृथक् सूत्रम् अकृत्वा एकमेव सूत्रम् आचार्येण कृतम् अभविष्यत् तदा किम् अभविष्यत्? अप्रतेः इत्यस्य सम्बन्धः यथा सदिना तथैव स्तम्भिनापि स्यात्। यथा प्रतेः परस्य सदेः शत्वं न भवति तथैव प्रतेः परस्य स्तन्भेः अपि शत्वं न भविष्यति। कदा? यदा एकं सूत्रं स्यात्। सदि स्तन्भ्योरप्रतेः इत्यस्य अर्थः भविष्यति प्रतिभिन्नात् उपसर्गात् परस्य सदेः इत्यस्य स्तन्भेः इत्यस्य च सकारस्य शत्वं भवति न तु प्रति इति उपसर्गात् परस्य। यथा प्रतिसीदति इत्यत्र न भवति शत्वं तथैव प्रतिष्टम्भः अत्रापि न स्यात् किन्तु अत्र इष्यते। अत्र प्रतिष्टम्भः इत्यत्र शत्वम् इष्यते प्रति इति उपसर्गात्। तत्र उपसर्गे इण वर्तते इकारः तस्मात् परः यः स्तम्भधातुः तस्य सकारस्य मूर्धन्यः भवति। मूर्धन्य शकार योग्य तकारस्य ष्टुत्वे प्रतिष्टम्भः इति रूपं सिद्ध्यति। तत्सिद्ध्यर्थम् एकं सूत्रम् अकृत्वा सूत्रद्वयं सूत्रितम् आचार्येण। अर्थः स्पष्टः जातः। स्तम्भिना सह अप्रतेः इत्यस्य अनन्वयार्थम् असम्बन्धार्थं पृथक् सूत्रं कृतम्। ततेन प्रतिना परस्यापि स्तन्भेः सकारस्य शत्वं भवति सदेः सकारस्य न भवति। प्रतिसीदति इत्यत्र शत्वं न भवति यतोहि अप्रतेः इति निषेधः वर्तते। प्रतिष्टम्भः प्रतिष्टम्भनाति प्रतिष्टम्भनोति येषु प्रयोगेषु भवति यतोहि अत्र अप्रत्यय इत्यस्य सम्बन्धो नास्ति। तत्र महाकविना कविकुल गुरुणा उक्तं श्लोकं प्रमाणयति। रघुवंशे रघुवंश महाकाव्ये महाकवेः कालिदासस्य पद्यमिदं वर्तते। किं? बाहु प्रतिष्टम्भ बिवृद्धमन्युः। एकः एव चरणः उल्लिखितः। संपूर्णं पद्यं स्मर्यते। रघुवंश महाकाव्ये द्वितीय सर्गे राज्ञो दिलीपस्य गोचारण प्रसंगे इदं पद्यं वर्तते। बाहु प्रतिष्टम्भ बिवृद्धमन्यु
रभ्यर्णमागस्कृतमस्पृशद्भिः राजा स्वतेजोभिरदह्यतान्तर् भोगीव मन्त्रौषधिरुद्धवीर्यः। इदं रघुवंशीयं पद्यं वर्तते। अर्थः अवगतः श्लोकस्य? नहीं। भोगी सर्पः उच्यते, मन्त्रौषधिरुद्धवीर्यः भोगी इव। यथा सर्पस्य विषः प्रतिरुध्यते केन? मंत्रेण, मंत्र द्वारा। मंत्रज्ञाः भवन्ति स्म। इदानीं तु के सन्ति वा इति न जाने। पुरा मंत्रज्ञाः भवन्ति स्म, ये मंत्र द्वारा सर्पस्य विषम अवरोधयन्ति स्म। सर्प विषः प्रभावी न भवति स्म। औषधिभिश्च तु इदानीम् अपि प्रतीकारः क्रियते एव। यं कञ्चन सर्पः दशति तस्य विषस्य प्रतीकारः चिकित्सालयेषु औषधिभिः क्रियते, उपचारः क्रियते। तो मंत्रैश्च औषधिभिश्च यस्य सर्पस्य विषः अवरुध्यते, सर्पस्य वीर्यं किं? विषः एव। यस्य वीर्यं विषः मंत्रद्वारा औषधिद्वारा च प्रतिबध्यते, सः सर्पः यथा स्ववीर्येण स्वयमेव दन्दह्यते, तथैव अयं राजा दिलीपः अपि स्ववीर्येण स्वयमेव प्रज्ज्वाल। भगवती नंदिनी परीक्षणार्थम एकं सिंहं स्वयं उद्भावितवती। तेन सिंहेन सा नंदिनी आक्रांता। तस्याः नंदिन्याः चीत्कारं श्रुत्वा राजा दिलीपः तां नंदिनीम् अपश्यत् यत् एकः सिंहः इमां नंदिनीम् आक्रामति। तदा तेन तं सिंहं हन्तुं स्कन्धदेशे स्थापितं यत् तूणीरं, तस्मात् तूणीरात् एकं बाणम् आकृष्य बाणसन्धानद्वारा सिंहं हन्तुं उपक्रमं कृतवान्। तदर्थं स्वकीयं हस्तं स्कन्धदेशे इत्थं निनाय। किन्तु यदा तस्य करस्य अंगुल्यः स्कन्धदेशं प्रति, तूणीरं प्रति गतवान्, तावदेव तस्य हस्तः तत्रैव श्लिष्टः इव। यथा फेविकोल इत्यनेन श्लिष्यते, तथैव श्लिष्टः इव सञ्जातः। सः तूणीरात् बाणम् उद्धर्तुम् असमर्थः सञ्जातः। का नाम कथा बाणसन्धानस्य। बाणसन्धानं स कथं कुर्यात्? तस्य तु हस्तः एव तत्र स्कन्धदेशे श्लिष्टः सञ्जातः। तदा तस्य क्रोधः, तस्य वीर्यं, तस्य पराक्रमः सर्वः अपि अवरुद्धः। किमपि कर्तुम् असमर्थः सञ्जातः। सिंहः आक्रामति नन्दिनीं, किन्तु सः किमपि प्रतीकारं कर्तुं समर्थो नास्ति। तस्य वर्णनं वर्तते अस्मिन् पद्ये। बाहु प्रतिष्ठम्भ बिवृद्ध मन्युः। बाहोः प्रतिष्ठम्भेन, तस्य बाहु स्कन्धदेशे तूणीरस्थाने प्रतिष्ठब्धः सञ्जातः। तो बाहोः यः प्रतिष्ठम्भः आश्लेषः, श्लेषः हिंदी में कहते हैं चिपक गया। तो जैसे उसका हाथ
यहाँ पर चिपक गया हो फेविकोल से, ऐसे ही हो गया, हिलडुल नहीं पाया उसका हाथ। तो बाहो यह प्रतिष्ठंभ, प्रतिष्ठंभ शब्द का प्रयोग इस तरह चिपकने अर्थ में है। तो बाहो प्रतिष्ठंभेन विवृद्धः मन्युः यस्य स बाहु प्रतिष्ठंभ विवृद्ध मन्युः। बाहो प्रतिष्ठंभेन किं जातम, राज्ञः मन्युः क्रोधः अत्यंतं वृद्धिं गतः। सः राजा कीदृशः अभवत्, तस्य दशा कीदृशी संजाता। अभ्यर्णमागस्कृतमस्पृशद्भिः, अभ्यर्णं समक्षम उपस्थितम यत् यह यह आगस्कृत, आगः अपराधः, आगः अपराधः करोति इति आगस्कृत, अपराध कर्ता, अपराधी कः वर्तते, सिंहः, सिंहेन अपराधः कृतः। कः अपराधः, नन्दिन्याः उपरि आक्रमणापराधः कृतः। किन्तु तम अपराधिनम् अपि राज्ञः पराक्रमः स्प्रष्टुं न अशक्नोत्। अभ्यर्णं समक्षम उपस्थितम् अपि अपराधिनं सिंहं दण्डयितुं तस्य पराक्रमः असफलः संजातः। यतोहि तेन बाणसन्धानम् एव कर्तुं न शक्यते, तस्य हस्तः एव श्लिष्टः संजातः। अभ्यर्णमागस्कृतमस्पृशद्भिः एतादृशः राजा, राजा स्ववीर्येण स्वपराक्रमेण स्वतेजसा स्वयमेव अदह्यत। राजा स्वतेजोभिरदह्यतान्तः, राजा दिलीपः स्वतेजोभिः स्वकीयैः वीर्यैः अग्निरूपैः सिंहस्य किमपि प्रतीकारं कर्तुं असमर्थैः स्वयं एव तेन तेजसा तेन वीर्येण वीर्यरूपेण अग्निना स्वयं एव अदह्यत। दाहम् अन्वभवत राजा, राजा भीतर ही भीतर जलने लगा अपने तेज से, तेज रूपी अग्नि से, क्योंकि कुछ कर नहीं सकता था, सिंह का कुछ बिगाड़ नहीं सकता था। यहाँ पर प्रतिष्ठंभ शब्द का प्रयोग किया है कालिदास ने। यदि अप्रत्यय का संबंध करेंगे स्तनभेह के साथ तो प्रतिष्ठंभ नहीं बनेगा ना, तब तो प्रतिस्तंभ होगा। लेकिन कवि ने किया है प्रतिष्ठंभ। कवि ना प्रतिष्ठंभ शब्द से प्रयोग कृतः तेन ज्ञायते यत् स्तनभेह इति सूत्रे अप्रत्यय इत्यस्य संबंधो नास्ति। यथा अन्येभ्यः उपसर्गेभ्यः परस्य स्तनभेः सकारस्य षत्वं भवति तथैव प्रत्ययः परस्यापि भवति। विष्टभनोति प्रतिष्ठभनोति, विष्टभनाति प्रतिष्ठभनाति। इदं समाधानं संजातम्। एक योगम अकृत्वा सूत्रद्वयकरणस्य इदं समाधानं यत् अप्रत्ययः इत्यस्य सम्बन्धः स्तम्भेन मास्तुत्। बाहु प्रतिष्ठम्भ विपरीतम्। जातं व्याख्यानम् अस्य सूत्रस्य। अग्रे सूत्रान्तरं वर्तते अवाच्चालम्बना विदूर्ययोः। अवाच् च आलम्बना विदूर्ययोः, आलम्बनं च आविदूर्यं च आलम्बना विदूर्ये तयोः आलम्बना विदूर्ययोः। एतौ द्वौ अर्थौ स्तः धातोः। आलम्बने धातोः अर्थे आविदूर्ये, अविदूरस्य भावः आविदूर्यं सामीप्यं, तस्मिन् अर्थे अवात् परस्यापि स्तनभेः सकारस्य षत्वं भवति। स्तनभेः इति सूत्रेण तु न भविष्यति, यतोहि तत्र तु उपसर्गस्थात् निमित्तात्। उपसर्गात् शृणोति इति सूत्रे उपसर्गपदम् उपसर्गस्थे लाक्षणिकं वर्तते इति पूर्वं तत्र व्याख्यातम्। उपसर्गस्थं यत् निमित्तं किम् इणरूपं, कवर्गरूपं तु नास्ति एव उपसर्गेषु।
तो उपसर्गस्थात् निमित्तात् इण रूपात् परस्य सकारस्य षत्वं भवति। अव इत्यत्र तु इण नास्ति निमित्त रूपम। यद्यपि वकारः इण अस्ति, अव वकारः इण अस्ति, इण घटितं वर्तते, किन्तु वकारात् परः अकारः व्यवधानम् अस्ति, अतः अकार व्यवधाने तु न भविष्यति। अव्यवहितं यत् वर्तते तद् वर्तते अकारः, वकारस्तु अकारात् पूर्वं व्यवहितं वर्तते। अतः अव इत्यस्मात् परस्य स्तन्भेः षकारस्य षत्वं स्तन्भेः इति सूत्रेण असिद्धं, तदर्थम् इदं सूत्रं कृतं। किम्? अवात् इत्युपसर्गात् परस्यापि स्तन्भेः सकारस्य षत्वं भवति। किंच तत्सत्वं द्वयोः एव अर्थयोः भवति, आलम्बने अर्थे आविदुर्ये च अर्थे, अर्थान्तरे न भवति। अवात् स्तन्भेः एतयोः अर्थयोः षत्वं स्यात्। अवः अतः अवष्टभ्नाति, अवष्टभ्नोति इति उदाहरणे भवतः अस्य सूत्रस्य। यदि आलम्बनम् अर्थम् अस्ति, यदि आविदुर्यम् अर्थः अस्ति तर्हि अन्येषु अर्थेषु अवस्तभ्नोति, अवस्तभ्नाति अयमपि प्रयोगः भवति, अयमेव प्रयोगः भवति। तत्र षत्वं न भवति। एतावत् पर्यन्तम् अत्र अद्य तिष्ठतु पाठः। वेश्च अश्मनो भोजने इत्यारभ्य सूत्रान्तराणि अग्रिमे पाठे व्याख्यास्यन्ते। ओम शांति शांति शांति।